सप्तः समिधाकृतः देवाजज्ञतन्मना अभद्रं पुरुषं वसुं तं यज्ञमैषपोख्यं पुरुषं जातग्रतः हेन देवायन्त साधारुषस्य तस्मादज्ञातसर्भूतः संवृतं वसुधाजं पञ्चचाचक्षवायवानम् आरण्यग्रामस्य तस्माज्ञातसर्भूतः रुचस्सामिरजज्ञे छन्दासकृतसमः तस्मादसायजायन्त एकेचो भयादतः व्यावृतकृतसमः तस्माज्जाददावः जत्पुरुषं विदधो कथिताविकल्पनं मुखं किमुष्को बाहु कावुपादुच्यते ब्राह्मणसंवासि वायुराजकृतः पुरुतदस्य प्रत्याभ्यं सुजायत चन्द्रमा मनसो जातः चक्षुषुजायत मुखाग्निश्च प्राणार्जायत नाभ्यां स्थिरख्यं शिष्टोर्धसमवर्तत पुरुतदस्य पदाभ्यं सुजायत चन्द्रमा मनसो जातः चक्षुषुजायत मुखाग्निश्च प्राणार्जायत नाभ्यां स्थिरख्यं शिष्टोर्धसमवर्तत पद्याभ्यां स्तोतत् तथा लोकार्पणं वेदाहं वेदं पुरुषं महान्तम् आदित्यवनतुस्तुपारे सर्वाणि रूपाणि विचन्दधीरः नामानि कृत्यावृतथास्ते धाता पुरुषोदधार शक्रविद्वान् विदसहस्रः त्वमेव विद्वान् त्वं भवति नान्यपन्थायनाय विद्यते जगन्निरन्तदेवः तानि धर्माणि प्रथमः महिमान् सचन्ते यत्र पूर्वेशा सन्ति देवाः पदभ्यः संगमतिरसहस्र विश्वकर्मसमुदाधि तस्य दृष्ट्वा विनुदेति कापुरुषसृजनाग्रे वेदाहं वेदं पुरुषं महान्तम् आदित्यवर्णतमस्तपरस्ता त्वमेव विद्वान् अमृतव्यं भवति नान्यपन्था विदतयनाय प्रजापतिस्तर्चिगर्भे अन्तः अजयामानं बहुधा विजायते तस्य धीरा परिचारणयोनि मरीचिनां पद्मश्रेदसः जो देवभिवादपति जो देवानां पुरोहितः गुरुवे